श्रीरामकृष्ण अष्टोत्तरशतनामस्तोत्रम्। श्रीरामचन्द्र श्रीकृष्ण सूर्यचन्द्रकुलोद्भवौ कौसल्यादेवकीपुत्रौ रामकृष्णौ गतिर्मम। दिव्यरूपौ दशरथ वसुदेवात्मसम्भवौ जानकी रुक्मिणीकान्तौ रामकृष्णौ गतिर्मम। अयोध्याद्वारकाधीशौ श्रीमद्राघवयादवौ श्रीकाकुत्स्थेन्द्रराजेन्द्रौ रामकृष्णौ गतिर्मम। शान्तासुभद्रासोदर्यौ सौमित्रीगदपूर्वजौ त्रेताद्वापरसम्भूतौ रामकृष्णौ गतिर्मम। विलम्बी विश्वावसुजौ सौम्यदक्षायणोद्भवौ वसन्तवर्षऋतुजौ रामकृष्णौ गतिर्मम। चैत्रश्रावणसम्भूतौ मेषसिंहाख्यमासजौ सितासितदलोद्भूतौ रामकृष्णौ गतिर्मम। नवमी स्वष्टमी जातौ सौम्यवासरसम्भवौ अदिति ब्रह्मताराजौ रामकृष्णौ गतिर्मम। मध्याह्नार्धनिशोत्पन्नौ कुलिरवृषलग्नजौ द्वात्रिंशल्लक्षणोपेतौ रामकृष्णौ गतिर्मम। दूर्वादलघनश्यामौ द्विचतुर्बाहुसम्भवौ कोदण्डचक्रहस्ताब्जौ रामकृष्णौ गतिर्मम। वसिष्ठगार्ग्यसचिवौ सिद्धार्थोद्धवमन्त्रिणौ गाधेयसान्दिपीशिष्यौ रामकृष्णौ गतिर्मम। लवप्रद्युम्नजनकौ कुशसाम्भसितान्वितौ हनुमद्गरुडारूढौ रामकृष्णौ गतिर्मम। ताटकापूतनाराती खरकंसशिरोहरौ काककालीयदर्पघ्नौ रामकृष्णौ गतिर्मम। कबन्धनरकाराती विराधमुरमर्दनौ दशास्य शिशुपालघ्नौ रामकृष्णौ गतिर्मम। अहल्यानृपशापघ्नौ शिवकंसधनुर्भिदौ लीलामानुषरूपाढ्यौ रामकृष्णौ गतिर्मम। दण्डकारण्यसञ्चारी बृन्दावनविहारिणौ एकानेककलत्राढ्यौ रामकृष्णौ गतिर्मम। शबरी द्रौपदीपूज्यौ जटायोर्भीष्ममुक्तिदौ मुनिपाण्डवसंरक्षौ रामकृष्णौ गतिर्मम। जामदग्न्याहङ्कृतिघ्न बाणासुरमदापहौ जयान्वितौ जगत्पूज्यौ रामकृष्णौ गतिर्मम। पितृवाक्यैकनिरतौ पितृबन्धविमोचकौ चीरपीताम्बरधरौ रामकृष्णौ गतिर्मम। सुमन्त्रदारुकाभिज्ञौ सारथी जगदीश्वरौ गुहापार्थप्रियसखौ रामकृष्णौ गतिर्मम। परन्तपौ शूर्पणखा रुक्मी वैरूप्यकारिणौ जम्बूकशङ्खचूडाग्नौ रामकृष्णौ गतिर्मम। समुद्रसेतुनिर्मातृ समुद्रकृतपत्तनौ। महासत्त्वमहामायौ रामकृष्णौ गतिर्मम। वीरौ विश्वामित्रधर्म यज्ञरक्षणतत्परौ दृढव्रतौ सुचरितौ रामकृष्णौ गतिर्मम। त्रिजटाख्य कुचेलाख्य द्विजदारिद्र्यहारिणौ योगिध्येयपदाम्भोजौ रामकृष्णौ गतिर्मम। महात्मानौ सप्तताल यमलार्जुनभञ्जनौ मारुताक्रूरवरदौ रामकृष्णौ गतिर्मम। शिवोपदिष्टगीतार्थ पार्थगीतोपदेशकौ वार्धीशशक्रमानघ्नौ रामकृष्णौ गतिर्मम। देवदेवौ कुम्भकर्ण दन्तवक्त्रनिषूदनौ वालीपौण्ड्रकहन्तारौ रामकृष्णौ गतिर्मम। दूषणत्रिशिरोहन्तृ साल्वाघासुरसूदनौ मारीचशकटध्वंसौ रामकृष्णौ गतिर्मम। सुग्रीवेष्टजरासन्ध तनयेप्सितराज्यदौ सत्यवाक्सत्यसङ्कल्पौ रामकृष्णौ गतिर्मम। विभीषणाभयश्रीद भगदत्ताभयप्रदौ जटाजूटकिरीटाद्यौ रामकृष्णौ गतिर्मम। चित्रकूटाचलावासी रैवताचललोलुपौ सर्वभूतहृदावासौ रामकृष्णौ गतिर्मम। शरभङ्गोत्तमपद मुचुकुन्दवरप्रदौ सच्चिदानन्दरूपाढ्यौ रामकृष्णौ गतिर्मम। ऋक्षवानरसेनाढ्य वृष्टियादवसैनिकौ परात्परौ जितामित्रौ रामकृष्णौ गतिर्मम। ऋषिसङ्घकृतातिथ्य मुनिपत्न्यर्पितोदनौ निरमयौ निरातङ्कौ रामकृष्णौ गतिर्मम। धराधरविनिर्भर्तृ गोवर्धनधरुद्धरौ सुबाहूशतधन्वघ्नौ रामकृष्णौ गतिर्मम। दशास्यान्वयसंहर्तृ दुर्योधनकुलान्तकौ सर्वभूतहितोद्युक्तौ रामकृष्णौ गतिर्मम। मृतशाखा मृगोज्जीवी मृतगो गोपजीवकौ ब्रह्मेन्द्राधिस्तुतिप्रीतौ रामकृष्णौ गतिर्मम। शिवलिङ्गप्रतिष्ठातृ कृतकैलासयात्रकौ निरञ्जनौ निष्कलङ्कौ रामकृष्णौ गतिर्मम। मृतद्विजसुतोज्जीवी विनष्टगुरुपुत्रदौ निर्ममौ निरहङ्कारौ रामकृष्णौ गतिर्मम। सरयू यमुनातीर विहारासक्तमानसौ वाल्मीकि व्याससंस्तुत्यौ रामकृष्णौ गतिर्मम। भूमिशार्चितपादाब्ज भूभारपरिहारकौ धर्मसंस्थापनोद्युक्तौ रामकृष्णौ गतिर्मम। राजराजप्रीतिकर राजेन्द्रान्वयपालकौ सर्वाभीष्टप्रदातारौ रामकृष्णौ गतिर्मम। इति श्रीरामकृष्णाष्टोत्तरशतनामस्तोत्रम्।